हरि ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ऋग्वेदीयं विष्णुसूक्तम् अस्य सूक्तस्य दीर्घतमा औचत्य ऋषिः त्रिष्टुभादीनि छन्दांसि विष्णुर्देवता ब्रह्मयज्ञजपे विनियोगः हरिः ॐ विष्णोर्नुगम् वीर्याणि प्रभो चय्यप्पाधिवानि विममे रजांसि यो अस्कमायदुत्तरं सधस्तं विचक्रमाणस्त्रेलो मृगाय प्रतद विष्णुस्तवते वीर्येण मृगो न भीमकुचरो गिरिष्ठाः यसि यो रुषु त्रिषु विक्रमणे स्वदीक्षयन्ति भुवना निविश्वा प्रविष्णवे शूरमे तुमन्मा गिरीक्षितौ मृगाय यवृष्णे य इदं दीर्घं प्रयतं सदस्तमेको विममे त्रिभिरितपदेभिः यस्य त्रिपूर्ण मधुना पदान्यक्षीयमाण स्वदाया मदन्ति यो त्रिदातु क्रोधिवे मुदद्यामे हो दाधारभुवना निविश्वा तदस्य प्रियमभिपातो अशिया नरो यत्र देवयवो मदन्ति उरुक्रमस्य सैवन्धुरित्ता विष्णो पदे परमे मधुव उत्सह तावासु न्युष्मासिगमध्यै यत्र गावो भूरिशृङ्गा अयासः अग्राहत दुर्गा यस्य भृष्णः परमं पदमवभाति भूरि हरिः ॐ अथ ऋग्वेदीयमन्त्रस्य प्रकृतिविकृतिपाठाः प्रारभ्यन्ते ॐ पदक्रमविशेषज्ञो वर्णक्रमविचक्षणः स्वरमात्राविशेषज्ञो गच्छेदाचार्यसम्पदं जटामालाशिखारेखा ध्वजो दण्डो रथो घनः अष्टौ विकृतयः प्रोक्ता क्रमपूर्वा महर्षिभिः अथ संहिता पाठः ओषधय संवदन्ते सोमेन सह राज्ञा यस्मै कृणोति ब्राह्म
हस्तम् राजन् पारयामसे अथ पदपाठः ओषधयः सं वदन्ते सोमेन सह रागे विराज्ञ यस्मै कृणोति ब्राह्मणः तं राजन् पारयामसेति पारयामसे अथ क्रमपाठः ओषधयः सं वदन्ते वदन्ते सोमेन सोमेन सह सह राज्ञेति राज्ञ यस्मै कृणोति ब्राह्मणः ब्राह्मणस्तं तं राजन् पारयामसेति पारयामसे अथ जटापाठः ओषधयः समोषधयः ओषधयः वदन्ते संवदन्ते वदन्ते सोमेन सोमेन वदन्ते सोमेन सोमेन सह सह सोमेन सोमेन सह सह यस्मै कृणोति ब्राह्मणो ब्राह्मणः कृणोति ब्राह्मणः ब्राह्मणस्तं तं ब्राह्मणो ब्राह्मणस्तं तं राजन् राजंस्तं तं राजन् राजन् पारयामसि पारयामसि राजन् पारयामसि पारयामसेति पारयामसे अथ घनपाठः ओषधयः समोषधयः ओषधयः संवदन्ते वदन्ते समोषधयः ओषधयः संवदन्ते संवदन्ते वदन्ते संवदन्ते सोमेन सोमेन वदन्ते संवदन्ते सोमेन वदन्ते सोमेन सोमेन वदन्ते सोमेन सह सोमेन वदन्ते सोमेन सह सोमेन सह सह सोमेन सोमेन सह राज्ञा सह सोमेन सोमेन सह राज्ञा सह सह राज्ञा राज्ञेति राज्ञा यस्मै कृणोति कृणोति यस्मै कृणोति ब्राह्मणो ब्राह्मणः कृणोति यस्मै कृणोति ब्राह्मणो ब्राह्मणः कृणोति ब्राह्मणस्तं तं ब्राह्मणः कृणोति ब्राह्मणस्तं ब्राह्मणस्तं तं ब्राह्मणो ब्राह्मणस्तं राजन् राजंस्तं ब्राह्मणो ब्राह्मणस्तं राजन् तं राजन् राजंस्तं तं राजन् पारयामसि राजंस्तं तं राजन् पारयामसि हरि ओम् इन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं मां ब्रह्म निराकुर्यां मां ब्रह्म निराकरो धनिराकरणमस्त्व निराकरणमेषु तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्ति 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 हरिः ॐ तत्सत् श्री